योगायै नमः श्रीमात्रे नमः अतिदानायै नमः श्रीमात्रे नमः अतिरूपायै नमः श्रीमात्रे नमः अतिकरुणायै नमः श्रीमात्रे नमः अतिभासे नमः श्रीमात्रे नमः विश्वरायै नमः श्रीमात्रे नमः यदाभोगायै नमः श्रीमात्रे नमः वितन्द्रायै नमः श्रीमात्रे नमः विहारहासहायै नमः श्रीमात्रे नमः शूर्पकारादिजनन्यै नमः श्रीमात्रे नमः शून्यदोषायै नमः श्रीमात्रे नमः शुचिप्रियायै नमः श्रीमात्रे नमः निःस्पृहायै नमः श्रीमात्रे नमः सस्पृहायै नमः श्रीमात्रे नमः नीलासपत्न्यै नमः श्रीमात्रे नमः निधिदायिन्यै नमः श्रीमात्रे नमः कुम्भस्तन्यै नमः श्रीमात्रे नमः कुन्दनदायै नमः श्रीमात्रे नमः कुङ्कुमालेपितायै नमः श्रीमात्रे नमः कुजायै नमः श्रीमात्रे नमः शास्त्रज्ञायै नमः श्रीमात्रे नमः शास्त्रजनन्यै नमः श्रीमात्रे नमः शास्त्रज्ञेयायै नमः श्रीमात्रे नमः श्रीनगायै नमः श्रीमात्रे नमः सत्यभासे नमः श्रीमात्रे नमः सत्यसङ्कल्पायै नमः श्रीमात्रे नमः सत्यकामायै नमः श्रीमात्रे नमः सरोजिन्यै नमः श्रीमात्रे नमः चन्द्रप्रियायै नमः श्रीमात्रे नमः चन्द्रगतायै नमः श्रीमात्रे नमः चन्द्रायै नमः श्रीमात्रे नमः चन्द्रसहोदर्यै नमः श्रीमात्रे नमः औदार्यै नमः श्रीमात्रे नमः औपमयै नमः श्रीमात्रे नमः प्रीतायै नमः श्रीमात्रे नमः गीतायै नमः श्रीमात्रे नमः ओतायै नमः श्रीमात्रे नमः गिरिस्थितायै नमः श्रीमात्रे नमः अन्वितायै नमः श्रीमात्रे नमः मूलायै नमः श्रीमात्रे नमः आर्तिध्वान्तपुञ्जरविप्रभायै नमः श्रीमात्रे नमः ॐ मङ्गलायै नमः श्रीमात्रे नमः ॐ मङ्गलपरायै नमः श्रीमात्रे नमः ॐ मृग्यायै नमः